श्रीगणेशाय न महा श्रीसङ्कष्टनाशनगणेशस्तोत्रं प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं, आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिन् द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यान् धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतीं जपेद्णपतीस्तोत्र षड्भिरमास लभेत् संवत्सरेण सिद्धिंच लशय अष्टभ्यो ब्राह्मणेभ्यच लिखित्वा समर्पे तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः श्रीनारदपुराणे सङ्कष्टनाशनं नाम गणेशस्तोत्रम्